अथाष्टमोऽध्यायः ओम नमश्चण्डिकायै अरुणां करुणातरंगिताक्षीं धृतपाशांकुशमुख्यचापहस्तां अणिमादिभिरावृतां ययुखैरहमित्येव विभावये भवानीं अहमित्येव विभावये भवानीं। ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधीन चेताशुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्ववलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशद् असुराणाङ्कुलानि वै शतंकुलानि धौम्राणां निर्गच्छन्तु ममाज्ञयाम् कालकादौ हृदा मौर्या कालकेयास्तथा सुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः आयातं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वनैः पूरयामास धरणी गगनान्तरं ततः सिंहो महानादम् अतीव कृतवान् नृप घण्टास्वनेन तन्नादानम्बिका चोपवृंहयत् धनुर्ज्या सिंहघण्टानां शब्दापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानाम् तन्निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हितच्छक्तिरसुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिबलया प्राप्ता चंद्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपैया विभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुं नारसिंही नृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा शत्रुस्तथैव सा ततः परिवृतास्ताभिरीशानो देवशक्तिभिः अन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकाम् ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवाशतनिनादिनी
सचाह धूम्रजटिलम् ईशानम् अपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुंभ निशुंभयोः ब्रूहि शुंभं निशुंभञ्च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत बलावले पादथ चेद् भवन्तो युद्धकांक्षिणः तदागच्छत तृप्यन्तु मच्छिमाः पिशितेन वः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः शर्वाख्यातं महासुराः अमर्षा पूरिता जग्मुर्यतः कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्तृष्टवृष्टिभिः बभर्षुरुद्धतामर्षास्तां देवीमरारयः सा च तां प्रहितां बाणाञ्छूलचक्रपरश्वधान् चिच्छेदलीलयाधमात धनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गप्रोथितांश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेप हतवीर्यान् हतौ जसः ब्रह्माणि चाकरोच्छत्रून् येन येनस्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघानकौमारी तथा शक्त्यातिकोपनाम् ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः प्रेत्याम् रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः वराहमूर्त्यान्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरान् नारसिंही चाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्च खादाथ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैरिनेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यास्तत्प्रमाणस्तदासुरः युजुधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिशेनाहतस्याशु तस्य शुश्रावशोनितम् समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरादरक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युजुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा बवाह रक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरश्रावसंभवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत् पृथक्
मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्या हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वैरक्तौघस्तेनासंच्छतशोऽसुराः तैश्चासुराश्रिक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमम् तान् विषन्नान् सुरान् दृष्ट्वा चण्डिका प्राहसत्वरा उवाच कालीं चामुण्डे विस्तरं वदनं कुरु मच्छस्त्रपादसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीच्छत्वं वक्त्रे नानेन वेगिताम् भक्षयन्ती चरणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यक्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् मुखेन कालीजगृहे रक्तबीजस्य शोनितम् ततो सावाजघानाथ गदया तत्र चण्डिकाम् न चास्या वेदनाञ्चक्रे गदापातोल्पिकामपि तस्या हतस्य देहात्तु बहुशुश्रावशोनितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता येस्या रक्तपातान् महासुराः तांश्चखादाथ चामुण्डा पपौ तस्य च शोनितम् देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः जघानरक्तबीजन्तं चामुण्डा पीतशोनितम् सपपातमहीपृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतुलम् अवापुस्त्रदशा नृप तेषां मातृगणो जातो ननरता श्रृङ्मदोद्धतः तेषां मातृगणो जातो ननरता श्रृङ्मदोद्धतः